वेदभाष्यकाराणां विषये एव पठिष्यामः। तत्र उपनिषत् ब्राह्मणसाहित्यं संहितासाहित्यं तु बहु पूर्वात् एव समाप्तमस्ति। संहिता तु समाप्ता अस्ति। तदनन्तरं ब्राह्मणसाहित्यं, तदनन्तरं आरण्यकसाहित्यं, ततः उपनिषत् साहित्यम् अपि अस्माभिः पठितम्। इदानीम् अस्माभिः अत्र वेदानां भाष्यकाराणां विषये एव किञ्चित् अवलोकयिष्यामः। भवन्तः के भाष्यकाराः, भवतां ज्ञाने के वेदभाष्यकाराः सन्ति? वदन्तु छात्राः, के वेदभाष्यकाराः सन्ति? के वेदभाष्यकाराः छात्राः? न कमपि भाष्यकारं भवन्तः पठितवन्तः? को भी भाष्यकार जानी न वेदर? अरे कौन सायण बोली कह भाष्यकार मु पचारुचे मो भाष्यर ना पचारुनी। हाँ सायण सायणकर कौ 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 थिरे भाष्य देखिबा को मिले? ऋग्वेदर अन्य वेदर भाष्य अछि कि नहीं? अन्य वेदर भाष्य अछि कि नहीं सायणकर? केही जानी ना विषय रे? अथा सबु वेदर भाष्य अच्छी सायणंकर। सायण चतुर्वेद भाष्य रचना करने सहित ब्राह्मण मानकर भाष्य रचना करिसंती एवं आरण्यक साहित्य मध्य भाष्य रचना करिसंती। जेहेतु एते विशाल साहित्य संहिता भी, ब्राह्मण भी, आरण्यक भी, चारि गोटे वेद शाखा, चारि गोटे वेदर पुणी कानो माध्यम दिन देखा जाए, काणुर केवल सायण भाष्य देखा जाए, माध्यम दिन रे सायण भाष्य नहीं। तुम मैंने माध्यम दिन बाजसेनी संहिता पढ़ुच, तार किए भाष्यकार, को भाष्यकार को पढ़ुच तुम मैंने? महिधर, केवल महिधर को पढ़ुच? आउ तुम बही रे सेठी 2 जण भाष्यकार भाष्य लेखा हेची। आउ जणे किए? उब्बट एवं महिधर कहूना। तेणु भाष्यकार ना पचारे मु पचारुची कहीं कही पारुना? तुम पाठ्यक्रम अच्छी अथच तुम कही पारबनी जदि केमती हम? हाँ उब्बट एवं महिधर होउछन्ति शुक्ल यजुर्वेदर माध्यम दिन संहितार भाष्यकार अटंती। हाँ तैत्तिरीय संहितार सेमती भट्ट भास्कर मिश्र भाष्य लिखिछन्ति एवं सायणकर मध्य भाष्य अछि, कारण तैत्तिरीय संहिता सायणकर निजस्व शाखा। हाँ तेबे सर्व तुमे मैंने एक कथा जानी रख, सायणकर समय होउछि पिला माने 14 शतक, माने 1300 केते रु 1300 केते एया होउछि सायणकर समय। एक कथा सायण विजयनगरम बोली राज्यर जे राजा थिले, राजा ना होउछि बुक्क। आगु को तुमर एई प्रसंग रे बहुत कथा आसीबो पढिबा पई, जथा तुमर ऋग्वेद भाष्य भूमिका आसीबो 4th सेमेस्टर रे, 3rd सेमेस्टर रे जमीन न्यायमाला विस्तार आसीबो। से सब थरे एई प्रसंग आगे सायणक विषय रे ही कहिबा हमर दरकार पडिबो भूमिका जानिबा। तेबे जेहेतु तुमे आमे सायण प्रशस्त सायणकर जेहेतु एते विस्तृत भाष्य एवं एते समग्र एते विशाल वैदिक साहित्य उपरे केवल एकमात्र सायणकर एते बड़ विशाल सब प्रायतः समस्त साहित्य को से कौन करिसेंती, भाष्यर समस्त वैदिक साहित्यर भाष्य रचना करिसेंती। उपनिषद ज्ञान कांड को जाई नाहंती जेहेतु से कर्मकांडी। सायण एवं माधवाचार्य के नाम शुणिथिबो तुम माने पंचदशी पढुछ पिला माने? अरे माधवाचार्य, हाँ माधवाचार्य विषय कौन जानिछ? पंचदशी रे कौन कह जाइछि? तार तो इंट्रोडक्शन कह जाइथिबो ना, सेतरे कौन कह जाइछि? माधवाचार्य किए? हाँ अरे पंचदश इंट्रोडक्शन रे तो गोटे बहीटे पढ़ला बेले आम तार ग्रंथकार विषय इंट्रोडक्शन रे उपक्रम रे तो जानुचे ना। तो माधवाचार्य कहले माधवाचार्य किए विषय कौन कहुई तुमको? पंचदशी बहीर भूमिका भी तुम पढ़ा दरकार, तुम जेहेतु बहीटा धरिच पढ़ापी। तो से कौन लिखाई माधवाचार्य विषय कौन लिखाई से? पिले माधवाचार्य विषय कौन लिखाई कि पढ़ुन कि तुम? पंचदशी बही अच्छी तुम पाखे पिला माने? पंचदशी बही तुम पाखे अच्छी? माधवाचार्य विद्यारण्य मुनि।
ମାଧବାଚାର୍ଯ୍ୟ ହଉଛନ୍ତି ବିଦ୍ୟାରଣ୍ୟ ମୁନି। ହଁ, ତାଙ୍କ ନାଁ ତାଙ୍କର ସେ ସନ୍ନ୍ୟାସ ନେବା ପରେ ତାଙ୍କର ନାଁ ବିଦ୍ୟାରଣ୍ୟ ମୁନି ହେଇଛି। ଆଉ ସେଇ ସମୟରେ ସେ ଏଇ ପଞ୍ଚଦଶୀ ଭଳି ଗ୍ରନ୍ଥ ରଚନା କରିଛନ୍ତି। ତା ପୂର୍ବରୁ ନୁହେଁ। ସେ ଯେତେବେଳେ ତାଙ୍କ ସେ ସନ୍ନ୍ୟାସ ନେବା ପରେ ସନ୍ନ୍ୟାସ ଆଶ୍ରମ ବଦଳିଗଲା। ତାଙ୍କ ଜୀବନର ପୂର୍ବ କଥା ତାଙ୍କର ଅଲଗା ଭିନ୍ନ କଥା, ପରବର୍ତ୍ତୀ ଜୀବନ ତାଙ୍କର ଭିନ୍ନ ଜୀବନ। ସେ ସମୟରେ ତାଙ୍କ ନାଁ ବିଦ୍ୟାରଣ୍ୟ ମୁନି ହେଲା। ସେ ଶଙ୍କରାଚାର୍ଯ୍ୟ ଶୃଙ୍ଗେରୀ ପୀଠର ଶଙ୍କରାଚାର୍ଯ୍ୟ ବି ହେଇଥିଲେ। ତେଣୁ ସେ ସମୟରେ ତାଙ୍କର ଉତ୍ତର ଜୀବନ କହିବାକୁ ଗଲେ ସନ୍ନ୍ୟାସ ଆଶ୍ରମରେ ସେ ବିଦ୍ୟାରଣ୍ୟ ମୁନି, ଯେଉଁ ସମୟରେ ସେ ପଞ୍ଚଦଶୀ ଗ୍ରନ୍ଥ ଲେଖିଛନ୍ତି। ତା ପୂର୍ବରୁ ସେ ମାଧବାଚାର୍ଯ୍ୟ, ଯିଏକି କର୍ମକାଣ୍ଡୀ ଥିଲେ। କର୍ମକାଣ୍ଡ ଥିଲେ ଏବଂ ସିଏ ହଉଛନ୍ତି ସାୟଣଙ୍କର ବଡ ଭାଇ। ଏ କଥା ତୁମେ ଜାଣି ରଖ ପିଲେ। ତମେ ଏମିତି ବୋକା ଭଳିଆ ଏମିତି ପାଠ ପଢିଲେ କେମିତି ହବ? ସବୁ କଥାର ସବୁ ପାଠ ସହିତ କନେକ୍ସନ ଅଛି, ସେଟାକୁ ତୁମେ ଜାଣିବା ନିହାତି ଜରୁରୀ ହେଲା। ତେଣୁ ସାୟଣଙ୍କର ବଡ ଭାଇ ହଉଛନ୍ତି ମାଧବାଚାର୍ଯ୍ୟ। ସାୟଣ ମାଧବ ଭାଷ୍ୟ ବୋଲି ସାୟଣଙ୍କର ଭାଷ୍ୟକୁ କୁହାଯାଏ। କାରଣ ଜଣେ ବ୍ୟକ୍ତି ଏତେ ଭାଷ୍ୟ ରଚନା କରିବା ଜୀବନ କାଳ ଭିତରେ ସମ୍ଭବ ନୁହେଁ। ସାୟଣ ଏବଂ ମାଧବ ଦୁଇ ଜଣ ଯାକ ବିଜୟନଗରମ ରାଜ୍ୟର ରାଜା, ବୁକଙ୍କର ରାଜସଭାରେ ରାଜ ପଣ୍ଡିତ, ରାଜ ପୁରୋହିତ ଏବଂ ମନ୍ତ୍ରୀ ପଦରେ ଅଧିଷ୍ଠିତ ଥିଲେ ହେଲା। ମନ୍ତ୍ରୀ ପଦରେ ଆଗେ ମାଧବାଚାର୍ଯ୍ୟ ଥିଲେ। ସେ ତାଙ୍କ ସନ୍ନ୍ୟାସ ନେବା ପରେ ସାୟଣାଚାର୍ଯ୍ୟ ସେଇ ପଦ ଗ୍ରହଣ କଲେ। ସେ ତାଙ୍କର ରାଜପୁରୋହିତ ବି, ପରାମର୍ଶଦାତା ବି, ବିଦ୍ୱାନ ମଣ୍ଡଳୀରେ ବି ମୁଖ୍ୟ ଏବଂ ତାଙ୍କର ମନ୍ତ୍ରୀ ପଦ ମଧ୍ୟ କିଛି ସମୟ ସେ ସମ୍ଭାଳିଛନ୍ତି। ତ ଏସବୁ କଥା ତାଙ୍କ ବିଷୟରେ ଜଣାଯାଏ। ବୋକ ମହିପତି ନିଜେ ବି ଜଣେ ବୈଦିକ ବିଦ୍ୱାନ ଥିଲେ ଏବଂ ତାଙ୍କର ବିଦ୍ୱତ୍ ସଭାରେ କେବଳ ସାୟଣ ମାଧବ ଯେ ଦୁଇ ଜଣ ଥିଲେ ସେ କଥା ନୁହେଁ। ସାୟଣ ମାଧବ ଏବଂ ତାଙ୍କର ଯୋଉ ଶିଷ୍ୟ ମଣ୍ଡଳୀ, ଏ ସମସ୍ତେ ମିଶିକି ଏତେ ସବୁ ଗ୍ରନ୍ଥ ରଚନା କରିଛନ୍ତି। ନଚେତ୍ ବ୍ୟକ୍ତି ବିଶେଷ ଏତେ କଥା କରିବା ଜୀବନ କାଳ ଭିତରେ ସମ୍ଭବ ନୁହେଁ। ସେଥିରେ ପୁଣି ମାଧବାଚାର୍ଯ୍ୟ ଅର୍ଦ୍ଧ ଜୀବନରେ ତାଙ୍କର ସନ୍ନ୍ୟାସ ନେଇ ସେ ତାଙ୍କର ଉତ୍ତର ଜୀବନ ସନ୍ନ୍ୟାସ ଆଶ୍ରମ ବିତେଇଲେ। ତେବେ ସାୟଣଙ୍କ ବିଷୟରେ ଆମେ ପଢିବା ପୂର୍ବରୁ ଆମେ ପ୍ରଥମେ ଋଗ୍ବେଦର ଭାଷ୍ୟ ବିଷୟରେ ପଢିବା। ଋଗ୍ବେଦର ବହୁତ ଅଛି ପିଲେ। ମୁଁ ତ ଭାଷ୍ୟଟାକୁ ଶୀଘ୍ର ସାରିବି କହୁଛି, ଦେଖିବା କ'ଣ ହଉଛି। ମୁଁ ବାଛି ବାଛିକି ଯୋଉଟା ଇମ୍ପୋର୍ଟାଣ୍ଟ ସେଗୁଡା କହିବି, ସବୁ ଆଉ ଗୋଟେ ଗୋଟେ କି କହିପାରିବିନି, ହେଲେ ସରିବନି। ଆମେ ସେକେଣ୍ଡ ସେମିଷ୍ଟର ପାଠ ଯେମିତି ବି ହଉ ଆମକୁ ଷ୍ଟାର୍ଟ କରିବାକୁ ପଡିବ। ଋଗ୍ବେଦସ୍ୟ ଭାଷ୍ୟକାରଃ ତମେ ପ୍ରଥମେ ଆଗେ କର। ଋଗ୍ବେଦସ୍ୟ ତମର ପଞ୍ଚଦଶୀ ବହି ଅଛି କି ନାଇଁ ମୁଁ ପଚାରିଲି, ତମେ କେହି ଉତ୍ତର ଦେଲନି ପିଲେ। ତାର ପଞ୍ଚଦଶୀ ବହି ନାହିଁ ଯଦି କେମିତି ପଢୁଛ? ପିଡିଏଫ ଅଛି। ହଁ, ପିଡିଏଫ ରେ ହିନ୍ଦୀ ଅନୁବାଦ ସହିତ ଅଛି, ଅର୍ଥ ଲେଖା ହେଇକି ଅଛି ସଂସ୍କୃତରେ। ଠିକ, ତାକୁ ପଢ ହେଲା। ଯୋଉ ପିଡିଏଫ ଅଛି ତାର ଭୂମିକାଟା, ଗୋଟେ ବହି ପଢିବ ମାନେ ତାର ଭୂମିକା ପଢିବା ନିହାତି ଜରୁରୀ ପିଲେ। ଆଉ ପଞ୍ଚଦଶୀ ଗୋଟେ ବହୁତ ସୁନ୍ଦର ବହି, ତାକୁ ପଢ ତୁମେ, ବହୁତ ଭଲ ଲାଗିବ। ବିଦ୍ୟାରଣ୍ୟ ମୁନି କରିଛନ୍ତି, କିନ୍ତୁ ତା ଦେହରେ ମାନେ ଜୀବନର ଯୋଉ ସାର, ବେଦାନ୍ତର ସାର, ପ୍ରକୃତି ସେ ସାର ତ ନୁହେଁ, ଏଲିମେଣ୍ଟାରୀ ସେଟା ପ୍ରାରମ୍ଭିକ ବେଦାନ୍ତ ଶାସ୍ତ୍ର ଯଦି କିଏ ପଢିବ ସେ ବହି ଆଗେ ଆରମ୍ଭ କରିବା ଦରକାର। ସେଥିପାଇଁ ଆଉ ବହୁତ ସୁନ୍ଦର ଭାବରେ ସେଥିରେ ସବୁ କୁହା ହେଇଛି। ଋଗ୍ବେଦର ଭାଷ୍ୟକାର, ହଁ, ଋଗ୍ବେଦର ଭାଷ୍ୟକାର ମାନଙ୍କ ବିଷୟରେ ସର୍ବପ୍ରାଚୀନ ଭାଷ୍ୟକାର କିଏ ପିଲାମାନେ ଜାଣିଛ କି? ଋଗ୍ବେଦର ଭାଷ୍ୟକାର ମାନଙ୍କ ମଧ୍ୟରେ ସର୍ବପ୍ରାଚୀନ ଭାଷ୍ୟକାର କିଏ ସେ କହିପାରିବ? ପାଣିନି ଭାଷ୍ୟକାର କୋଉଦିନ ହେଲେ? ଆରେ ତମେ ଗୁଡାକ ପାଠ ଜମା ପଢୁନ, ମୁଁ ଦେଖୁଛି। ପାଣିନି ଭାଷ୍ୟକାର କେତେବେଳେ ହେଲେ? ପାଣିନି ସୂତ୍ରକାର, ଅଷ୍ଟାଧ୍ୟାୟୀ ସୂତ୍ରର ପ୍ରଣେତା। ସେ ଭାଷ୍ୟ କୋଉଦିନ କଲେ? ହଁ, ଆଚ୍ଛା ମତେ କୁହ, ଅଷ୍ଟାଧ୍ୟାୟୀର ସବୁ ଶାସ୍ତ୍ରର ଗୋଟେ ପରମ୍ପରା ଅଛି। ଆଗେ ସୂତ୍ର, ସେଇଟା ତ ଅଲଗା କଥା ଆସିବ। ଏଇଠି ଆମେ ବେଦଟା ମନ୍ତ୍ରର ଭାଷ୍ୟ ସେଇ କଥା ପଡିଛି। ଆମର ସଂହିତା ଭାଗର ଭାଷ୍ୟ କଥା ଏଠି ପଡିଛି। ସଂହିତା ହଉ, ବ୍ରାହ୍ମଣ ହଉ, ଆରଣ୍ୟକ ହଉ, ସେ କଥାର ଭାଷ୍ୟ ପଡିଛି। ଆମର ଶାସ୍ତ୍ର ଟ୍ରାଡିସନରେ ଆଗେ ସୂତ୍ର ଲେଖାଯାଏ, ତାପରେ ବାର୍ତ୍ତିକ ଲେଖାଯାଏ, ତାପରେ ଭାଷ୍ୟ ଲେଖାଯାଏ। ତେବେ ଏଠି ସଂହିତା, ବ୍ରାହ୍ମଣ, ଆରଣ୍ୟକ ଆର ମଧ୍ୟ ଭାଷ୍ୟ ହେଇଛି। ଭାଷ୍ୟ କହିଲେ ଇଂରାଜୀରେ ତାକୁ କମେଣ୍ଟାରୀ କୁହାଯାଉଛି, ମାନେ ବିସ୍ତୃତ ବ୍ୟାଖ୍ୟା। ତୁମର ନୋଟ୍ସ କହିବ ବା ଟୀକା କହିଲେ ଗୋଟେ କଥା। ଟୀକା କହିଲେ କିଛି କିଛି ଟେକ୍ନିକାଲ ଟର୍ମ ବା ଇମ୍ପୋର୍ଟାଣ୍ଟ ପଦ ମାନଙ୍କର ଅର୍ଥ କେବଳ କହିଦିଆଯିବ। କିନ୍ତୁ ଭାଷ୍ୟ କହିଲେ ପୁରା ଯାହା ଯାହା କୁହାଯାଇଛି ସବୁ ମାନେ ତୁମର ପୁରା ବାକ୍ୟଟାକୁ ବିସ୍ତୃତ ଭାବରେ ବର୍ଣ୍ଣନା କରାଯାଇଥିବ। ଖାଲି ଯେ ଅର୍ଥ କୁହାଯିବ ଲାଇନ ବାଇ ଲାଇନ ସେ କଥା ନୁହେଁ, ସେଟା ଟ୍ରାନ୍ସଲେସନ ହେଇଯିବ। କେବଳ ଅର୍ଥ କହିଦେଲେ ଅନୁବାଦ, କେବଳ ନିର୍ଦ୍ଦିଷ୍ଟ ପଦ ମାନଙ୍କର ଅର୍ଥ କହିଲେ ଟୀକା,
किंतु पूरा विस्तृत वर्णना कले से कौन कहुई अर्थ को अर्थ भी है बुझा बुझा भी है व्याकरण भी तादेह अच्छी सायणक भाष्य तुम मैंने बीए क्लास सब पढ़ी के आस संहिता मानकर तुम देखीच केते टीका टिप्पणी तादेह दिखाई प्रति पदर केमती केते केते भाष्यकार मान ना से लिखाई तुम जब निरंजन पति बही पढ़ी स्कंद स्वामी भेंकट माधव केते केते लोक ना लिखाई सब केमती भूलीगल मो भाष्यकार ना पचारे कि कहून केमती जन को ना कहीकि रही जाऊच तुम देख मुझे कथा कहवाक बेल ना तुम निजे पढ़ तुम निजे कि पढ़ुन जिते शुण जमी गोटे चाष जमी को जिते कर्षण करते हल कर चाष कर मानने कर से मटीटा से नरम हम और उर्वर हम उर्वर हेले शस्य संपत्ति भल हुए सेमती तुम्हें गोटे पाठ को जिते पढ़ जिते भल भाव जिते टा बही रेफरेन्स नब पढ़ार अभ्यास रख बिले हाँ जिते बही यहाँ गोटे हिंदी रे गोटे बही अच्छी संस्कृत रे बही अच्छी ओडिया रे बही अच्छी इंग्राजी रे बही अच्छी मो जो सिलेबस रे 30टा बहीर ना देछि पिले 30टा मते मते मो विरोधर सम्मुखीन होइछि एते बही ना काहे कि दउचंदी पिला माने कन्फ्यूजन हेबे किंतु मो देछि एथि पई तुमे माने जानो जे गोटे पाठ रे केते केते रेफरेन्स बही अछि सेथि पई मो देछि तुमे तुमे जतपर नास्ते चेष्टा कर मुख्य मुख्य बही तुमे संस्कृत निश्चय पढ़िबो जेहेतु संस्कृत रे लिखिबो हाँ किंतु हिंदी भी पढ़ कारण मूल बहीटा हूँ हिंदी से हिंदी अनुवाद हूँ से संस्कृत तार जदि बुझी पारुना आहरी तुम कनसेप्ट क्लियर हाँपाई ओडिया मातृभाषा अभिनव चंद्र दास बही मिलूँ पढ़ जहाँ बीए क्लास रे किनिथिबो सेटा पढ़ तन तन करी हेले तुम जिनसटा क्लियर हो एवं भाषा लिखिबार अभ्यास कर संस्कृत रे लिखिबा एते सहज नुहे बिले जेहेतु तुम लिखिकी आसीन हाँ जदि तुम मूलर लिखि था संस्कृत रे तेबे एटा लिखिबा तुमको एमए क्लास रे सहज होता किंतु आमर से सिस्टम रे कथा नाही तुमे माने लिखि ना है तेणु लेखा अभ्यास कर न्यूज शुण मु कहूँ बार बार तुमको ये गोटे भाषा प्रावीण्य आसवा दरकार नचेत भाषा पढ़ी लाभ कौन जब गोटे भाषा तुम प्रावीण्य हिंदी पढ़ुवा लोक मैंने कौन ओडिया लिखुंट ना इंग्राजी पढ़ुवा लोक मैंने से भाषा को हिंदी ना ओडिया लिखुंट तेणु संस्कृत को संस्कृत लिखा से कल्चर कल्चर बोली कह जाए से अध्ययन करवा दरकार है तेणु बहुत आमर विशाल विशाल साहित्य वैदिक वाङ्मयर जहाँ जहाँ कथा तुम विशाल साहित्य को तो जीवनी आम निर्दिष्ट होती सिलेबस से सिलेबस रे जो बही अच्छी से बहीर गोटे बही एटलिस्ट निश्चय पढ़िबो ता बाद जदि आउ गोटे दीटा बही पढ़िबो ताहले भल अच्छा स्कंद स्वामी होचंदी सर्वप्राचीन भाष्यकार पिले ऋग्वेदर जे स्कंद स्वामी भाष्य एवं भी उपलब्ध होची कोठी कोठी निश्चित भाव में अच्छी किंतु पूर्णतया उपलब्ध होनी पूर्ण मात्रा किछि नष्ट हो जाइछि तो स्कंद स्वामी होचंती से कहा जाउछि प्राचीन सबुठ प्राचीन भाष्यकार ये सर्ट क्वेश्चन आसे सर्वप्राचीन वेद भाष्यकार कह है ए प्रकार पढ़े सर्वकी ऋग्वेद सर्वप्राचीन ऋग्वेद भाष्यकार कह निश्चित पढ़े इटा सर्वप्राचीन वेद भाष्यकार पढ़िबो पढ़िले भी जहाँ ऋग्वेद भाष्यकार पढ़ले भी सेया वेद भाष्यकार पब्लिक रे ऋग्वेदस्य भाष्यकार ऋग्वेद भाष्यकार कह ऋग्वेद भाष्यकार कह स्कंद स्वामी स्कंद स्वामी स्कंद स्वामी होचंती सर्वप्राचीन भाष्यकार ऋग्वेदर स्कंद स्वामी गुजरात राजधानी बल्लभी से समय बल्लभी तार राजधानी थिला तमाने गुजरात वासी बोली आमे जानिले हाँ तांकर निवास स्थान गुर्जर देशस्य बल्लभी नगरे आसीत् तस्य जन्म तस्य वासस्थानं गुजरात गुर्जर राज्य बोली कह जाए गुजरात प्रदेशस्य गुजरात राज्यस्य बल्लभी नगरे आसीत् गुजरात बल्लभी रे थिले तांको पितांकर नाम भर्तृध्रुव तस्य पितुः नाम लेख संधि कहले तुमर बुझिबा मुश्किल हेबो पितुः नाम भर्तृध्रुव ठीक लिखिबो भर्तृध्रुव तांका पितांकर नाम थिला
ऋग्वेदर भाष्यर प्रथम अष्टक अष्टक क्रम से जो आमर विभाजन है ऋग्वेद से क्रम से भाष्य से प्रकार क्रम विभाजन रे भाष्य लिखिं बलभि विनिवास्य एतां मृगार्थ एतां ऋगार्थम् अगम संहृतिं भर्तृध्रुव सुतश्चेके भर्तृध्रुवंकर सुत स्कंद स्वामी यथा स्मृति तुम बहिरे श्लोक अच्छी पिले तुम मानक बहिरे श्लोक अच्छी अस्तु अस्तु तर्हि स्कंदस्वामी तांकर आ गोटे इम्पोर्टेंट कथा हला जे शतपथ ब्राह्मणस्य भाष्यकारः वर्तते हरिस्वामी शतपथ ब्राह्मणस्य भाष्य सायण भाष्यमपि प्राप्यते शतपथ ब्राह्मणस्य हरिस्वामी भाष्यमपि विस्तृततया सायण भाष्ये न किञ्चित् तथैव विस्तृतं लिखितमस्ति परन्तु शतपथ ब्राह्मणस्य हरिस्वामी भाष्यं विस्तृतरूपेण लिखितमस्ति तत्र हरिस्वामी यः अछि हरिस्वामिना सह अस्य स्कंदस्वामिनः सम्बन्धः वर्तते त स्कंदस्वामी स्कंदस्वामी हरिस्वामिनः जः तत्र ब्राह्मणस्य भाष्यकारः सः एषः स्कंदस्वामी संहिताभागस्य भाष्यकारः अतः हरिस्वामिनः गुरुः स्कंदस्वामी एवं लिखतु शतपथ ब्राह्मणस्य भाष्यकारस्य हरिस्वामिनः गुरुः स्कंदस्वामी इति गुरुः स्कंदस्वामी इति तदर्थमपि एकः श्लोकः वर्तते नागरस्वामी तत्र श्रीगुहस्वामिनन्दनः तत्र जाजि प्रमाणज्ञः आढ्यो लक्ष्म्या समेधितः तन्नन्दनो हरिस्वामी प्रस्फुरेत् अवेदिमान् त्रयी व्याख्यानधौरेयः अधीततन्त्रो गुरोर्मुखात् तंकर गुरुः एषः अस्य हरिस्वामिनः गुरुः स्कंदस्वामी यः सम्राट् कृतवान् सप्त सोमसंस्थाः तथार्थ श्रुतिं व्याख्यायां कृत्वा अध्यापयानमां श्री स्कंदस्वामी अस्ति मे गुरुः सम्पूर्णः श्लोकः यदि स्मरणं न भवति तर्हि अन्तिम श्लोकांशं लिखतु व्याख्यां कृत्वा अध्यापयानमां व्याख्यां कृत्वा किं व्याख्यां कृत्वा ऋग्वेदं व्याख्यां कृत्वा एषः स्कंदस्वामी हरिस्वामिनम् अध्यापितवान् इति तत्र हरिस्वामी स्वस्य भाष्यरचनाकालेपि तस्य समयः उल्लिखितवान् अस्ति यद् अवदानां कलेर्जग्मुः 37 शतानि वै 40 सभाश्चान्यः तदा भाष्यम् इदं कृतं तदा तेन ऋग्वेदस्य भाष्यं कृतं तद्विषये हरिस्वामिना स्वस्य भाष्यस्य प्रारम्भे एव लिखितमस्ति यदा अवदानां वर्षाणां कलेर्जग्मः कलियुगस्य यदा अवदानं वर्षेत 37 शतानि 37 जग्मुः 37 शतानि 40 इति कलियुगाब्दः 37 शत 40 कलियुगाब्दे तत्र पञ्जिकासु तत्र पुनः अस्माकं दीनपञ्जिकासु कलियुगाब्द शकाब्द इत्यादयः लिखिताः भवन्ति कदाचित् पश्यन्तु 37 कलियुगाब्दे अनेन स्कंदस्वामिना ऋग्वेदभाष्यं लिखितम् ऋग्वेदभाष्यं लिखितम् तत्र कलियुगस्य प्रारम्भः विक्रमसंवत्सरात् प्राक् एव सञ्जातः विक्रमसंवत् पूर्वे 45 अब्दे 45 विक्रमसंवत्सरे तदर्थं तत्र यदि ख्रीष्टपूर्वेण वयं वदिष्यामः तर्हि 31 द्वि ख्रीष्टपूर्वे अहं लिखामि तत्र समानं भवति विक्रमसंवत् एषः समयः कलियुगाब्दः समानं कलियुगाब्दः समानः भवति
त्रिंशत्शत उत्तर त्रिंशत्शत पञ्चचत्वारिंशत् विक्रमसंवत्सरेण सह विक्रमसंवत् विक्रमसंवत् पुनः ख्रीष्टाब्दे यदि वयं प्रकाशयिष्यामः तर्हि अस्य समानता वर्तते एकत्रिंशत्शतद्वि ख्रीष्टपूर्वे ख्रीष्टपूर्वे ऋग्वेदस्य इदं ऋग्वेदस्य सर्वप्रथमभाष्यं लिखितमासीत् इति वक्तुं शक्नुमः। ईसापूर्वे ख्रीष्टपूर्वे न तु परे। तर्हि इदानीं प्रायेण 5,000 प्राक् एव ऋग्वेदस्य प्रथमं भाष्यं लिखितम् आसीत् इति वक्तुं शक्यते। सत्य 3000 एठी एबे 2000 वर्ष हेई सारलाणी 2100 वर्ष हबा सेठी 3100 वर्ष एठी 2100 वर्ष हेले 5200 वर्ष हेलाणी पिले ऋग्वेदर प्रथम भाष्य जेबे लेखा हेछि ता माने ऋग्वेद तार यथेष्ट पूर्वरु हो कि तत्पूर्वरु तो निश्चित भाबरे अछि ता माने 5200 वर्ष पूर्वरु ऋग्वेद निश्चित भाबरे अछि नचे तार प्रथम भाष्य केमति लेखा हला हला एटा होछि पिले कथा तापरे सेठी से आउरी गोटे कथा कहउचंती जे स्कंद स्वामी न्यासस्य भाष्यस्य भाष्य विषय रे से कहउचंती हरिस्वामींकर शतपथ ब्राह्मण ता परे हेछि तो एई भली कथा तेबे से कहउचंती स्कंद स्वामी ऋग्वेदर भाष्य जतबेले कले ताको करिकि हरिस्वामी को से पढेइचंती तेनो स्कंद स्वामींकर समय से कहउचंती जे विक्रम संवत 682 बोली कहउचंती यदि ता हुए नै एते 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 पूर्वरु नै एटा ऋग्वेदर समय पिले भाष्य एते पूर्वरु हेइनि ऋग्वेदस्य समयः इति भाष्य बोली लेखनि पिले ऋग्वेदस्य समयः बोली से कहउचंती आ परे ऋग्वेदर समय बोली कथा से कहउचंती आउ तार से आर भाष्य करिचंती केतेबेले विक्रम संवत प्रसिद्ध रूपेण तत्र प्रचलिता आसीत् विक्रम संवत 682 उत्तर 600 विक्रम संवत ख्रीष्टाब्दे प्रकाशने तद्भवति पञ्चविंश उत्तर 600 ख्रीष्टाब्दे स्कंदस्वामिनः भाष्यं स्कंदस्वामिना भाष्यं रचितं स्कंदस्वामिना भाष्यं रचितं स्कंदस्वामिना भाष्यं रचितम् इति अतः ते वदन्ति गवेषकाः जे स्कंदस्वामिनः समय बाणभट्टस्य समयस्य समीपवर्ती एषः स्कंदस्वामी बाणभट्टस्य समसामयिकः इति गवेषकानां मतेन बाणभट्टेन किं रचितमस्ति गवेषकानां मतेन स्कंदस्वामिनः समयः स्कंदस्वामी एवं करोतु स्कंदस्वामी बाणभट्टस्य बाणभट्टेन किं रचितमस्ति छात्राः समसामयिकः कादम्बरी शोभनं ततः कादम्बरी कीदृशी एकः कीदृशः ग्रन्थः कादम्बरी हर्षचरितं कादम्बरी इति ग्रन्थद्वयं बाणभट्टस्य प्रसिद्धं गद्यसाहित्ये बाणभट्टस्य प्रसिद्धिः वर्तते दीर्घवाक्यानि तेन लिखितानि भवन्ति तत्र कथा आख्यायिका इति गद्यसाहित्यस्य भेदद्वयं तद्भेदद्वये कथा आख्यायिका मनोनिविष्टा परिकल्पिता कल्पनाप्रसूता या सा कथा तथा इतिहासप्रसिद्धा च सा आख्यायिका एवं रूपेण तत्र कथा आख्यायिकयोः भेदः तत्र लिखितमस्ति संस्कृतसाहित्ये इतिहासग्रन्थे
न, स्कन्दस्वामिना पुनः यास्कस्य निरुक्तस्य उपरि एका टीका लिखिता अस्ति। स्कन्दस्वामिना निरुक्तस्य उपरि टीका लिखिता अस्ति। टीका लिखिता अस्ति। सा टीका इदानीं नोपलभ्यते प्रायेण। पुनः एवं रूपेण स्कन्दस्वामिनः भाष्यम् अतीव विशदभाष्यं बृहद्भाष्यं माने विस्तृततया तेन लिखितमस्ति। तस्य भाष्यस्य वैशिष्ट्यम् इति लिखतु। भाष्यस्य वैशिष्ट्यं विस्तृतं भाष्यं तत्र विस्तृतं भाष्यं पुनः किं वैशिष्ट्यमस्ति प्रतिसूक्तस्य प्रारम्भे ऋषिछन्ददेवता विनियोगपुरस्सरं तेन एव भाष्यं कृतमस्ति। प्रतिसूक्तं यथा सायणेन कृतमस्ति। प्रतिसूक्तं ऋषि छन्दो देवता विनियोगपूर्वकं भाष्यं लिखितमस्ति। पुनः तत्र भाष्ये पुनः विविधानां शास्त्राणाम् उपयोगः तेन कृतः अस्ति। विविधानां शास्त्राणां सहायेन एव तेन भाष्यलेखनं कृतमस्ति। निघण्टुग्रन्थस्य निरुक्तस्य तत्र पुनः व्याकरणादिकस्य सहायेन एव तेन भाष्यं लिखितमस्ति। प्रायेण निघण्टुग्रन्थस्य निरुक्तग्रन्थस्य च निरुक्तस्य च सहायेन तेन भाष्यं कृतमस्ति। अस्तु, अनेन अस्य भाष्यमिदं ऋग्वेदस्य भाष्यमिदम् असम्पूर्णं। ऋग्वेदस्य भाष्यमिदं तेन न कृतमस्ति, सम्पूर्णतया नोपलभ्यते न। तेन सम्पूर्णस्य ऋग्वेदस्य भाष्यं न कृतमस्ति। ऋग्वेदस्य भाष्यमिदम् असम्पूर्णम्। कतिपर्यन्तं तेन भाष्यं कृतं? चतुर्थ अष्टकस्य अष्टकपर्यन्तम् एव तेन अष्टकानि सन्ति। केवलं चतुर्थाष्टकपर्यन्तं तेन भाष्यं कृतमस्ति। चतुर्थाष्टकपर्यन्तं तेन भाष्यं कृतमस्ति। अनन्तशयनग्रन्थावलितः शेष अन्यकतिपयैः आचार्यैः परवर्ती आचार्यैः सम्पूर्णभाष्यं कर्तुं चेष्टा कृता अस्ति। अस्य ग्रन्थस्य प्रकाशनम् अनन्तशयनग्रन्थावलितः प्रायेण अनन्तशयनग्रन्थावलितः गुजरातराज्यात् महाराष्ट्रराज्यात् वा न लिखितमस्ति। तत्र प्रकाशितः अस्ति अयं भाष्यग्रन्थः। तदनन्तरं नारायणः इति एकः भाष्यकारः वर्तते। केवलं नाम्ना एव जानातु, एषः न तथैव प्रसिद्धः। नारायणः अपि एकः भाष्यकारः। तत्र एवम् एकः श्लोकः वर्तते। स्कन्दस्वामी नारायण, प्राचीनभाष्यकाराणां क्रमः एवं स्कन्दस्वामी नारायणः
उद्गीथ इति ते क्रमात् अयं ऋग्वेदभाष्यकाराणां क्रमः उद्गीथ इति ते क्रमात् उद्गीथ इति ते क्रमात् ततः चक्रुः सहैकं ऋगुभाष्यं चक्रुः सहैकं ऋगुभाष्यं सहेकं सहैकं ऋगुभाष्यं पदवाक्यार्थगोचरम् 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 इति एवम् एतेषां भाष्यकाराणां विषये क्रमात् तर्हि अयमेव क्रमः स्कन्दस्वामिनः अनन्तरं नारायणः एव भाष्यकारः इति अस्मात् एव श्लोकात् ज्ञायते अस्य नारायणस्य विषये न तथा विशेषं किञ्चित् तथ्यम् उपलभ्यते सामभाष्यकारः माधवः अस्य पिता माधवस्य पिता अयं नारायणः सामभाष्यकारस्य इति किञ्चित् इति किञ्चिदेव तथ्यं सामभाष्यकारस्य माधवस्य माधवभाष्यकार बहुरूपति त्रिविधः माधवः वर्तन्ते सामभाष्यकारस्य माधवः अस्य पिता इति कतिपयानां मतम् अस्तु तदनन्तरम् उद्गीथः एकः प्रसिद्धः भाष्यकारः उद्गीथविषये एव किञ्चित् जानन्तु उद्गीथः क्रमेण यदि गच्छामः तर्हि उद्गीथः तृतीयः वेदभाष्यकारः ऋग्वेदस्य भाष्यकारः उद्गीथ शब्देन ज्ञायते सामवेदेन सह सम्पर्कः परन्तु उद्गीथ नामधारी व्यक्तिविशेषः ऋग्वेदस्य भाष्यकारः इति वेङ्कटमाधवस्य कथनानुसारं उद्गीथः स्कन्दस्वामिनः भाष्यसहायेन एव स्वस्य भाष्यं लिखितमस्ति स्कन्दस्वामिनः भाष्यसहायेन स्कन्दस्वामिनः भाष्यसहायेन एव अनेन स्वस्य भाष्यं रचितमस्ति अस्तु स्वस्य भाष्यं रचितमस्ति प्रति अध्याय समाप्तौ अनेन लिखितमस्ति बनबासी विनिर्गताचार्यस्य उद्गीथस्य कृता ऋग्वेदभाष्य अध्यायः समाप्तः अनेन परिज्ञायते एषः उद्गीथाचार्यः बनबासी आसीत् वानप्रस्थजीवने अरण्ये निवसमानः आसीत् इदं वाक्यं भवतां पुस्तके वर्तते वा बनवासी विनिर्गताचार्यस्य उद्गीथस्य इति वाक्यं वर्तते वा छात्राः अस्तु तर्हि इदं वाक्यं लिखतु लेखनात् अनन्तरं लिखन्तु अनेन ज्ञायते यत् एषः उद्गीथः वानप्रस्थाश्रमे वसन् ऋग्भाष्यं लिखितम् ऋग्भाष्यं लिखितवान् उद्गीथः वर्तते खलु ऋग्भाष्यं लिखितवान् इति अस्तु अतः पुनः अग्रे गच्छामः तत्र उद्गीथ न केवलं सायणस्य उद्गीथेन तत्र तस्य निवासस्थानम् एषः कर्णाटकराज्यस्य निवासी इति कर्णाटकदेशस्य पश्चिमभागे कस्मिंश्चित् वने एव अस्य निवासः आसीत् कर्णाटकदेशस्य समीपस्य इति कतिपयाः वदन्ति कतिपये जनाः वदन्ति तत्र
कर्णाटकस्य कर्णाटकस्य पश्चिमभागे पश्चिमभागे कस्मिंश्चित् वनप्रदेशे कस्मिंश्चित् वनप्रदेशे अस्य निवासः अस्य निवासः आसीत् निवास आसीत् इति लिखतु। उद्वेधस्य भाष्यस्य अनुसरणम् आचार्येण आत्मारामेण अथवा आचार्येण सायणेन इति उभाभ्यामेव कृतमस्ति। सायणभाष्योपरि उद्गीतभाष्यस्य प्रभावः दृश्यते इति एकं वाक्यं लिखतु। भाष्यस्य उपरि सायणभाष्यस्य उपरि उद्गीतस्य भाष्यप्रभावः उद्गीतभाष्यप्रभावः इति करोतु। उद्गीत भाष्यप्रभावः दृश्यते। भाष्यप्रभावः इति एकवाक्यं स्यात्, एकः शब्दः स्यात्, भाष्यप्रभावः दृश्यते। अस्तु। उद्गीतेन तत्र दशममण्डलस्य उद्गीतेन दशममण्डलस्य पञ्चमसूक्तादारभ्य 83 उपलभ्यते। तनु पूर्णतया न उपलभ्यते। इदमपि भाष्यं पूर्णतया न उपलभ्यते। इदमपि भाष्यं वस्तुतः स्यात् खलु, कुत्र किं कुत्र तत्र नष्टं स्यात् वा केन चोरितं स्यात् वा किं तत्र नष्टं स्यात् इति यावत् शक्यं वक्तुं शक्यते। इदमपि भाष्यं पूर्णतया नोपलभ्यते, पूर्णतया नोपलभ्यते। अत्र दशममण्डलस्य परन्तु पश्यतु, केवलं दार्शनिकमण्डलस्य दशममण्डलस्य पञ्चमसूक्तात् पञ्चमसूक्तात् 83 सूक्तपर्यन्तं मन्त्राणां भाष्यम् उपलभ्यते। भाष्यम् उपलभ्यते, बहु स्वल्पम् एव इदं भाष्यं तत्र उपलभ्यते। लाहोर्तः प्रथमतया DAV कॉलेज लाहोर्तः प्रथमतया इदं भाष्यं प्रकाशितमासीत्। कदा कदा न 35 शताब्द्यामेव तत्र DAV कॉलेज लाहोर्तः DAV महाविद्यालयात् लाहोर स्थितात् DAV महाविद्यालयात् लाहोर स्थितात् DAV महाविद्यालयात् 1935 ख्रीष्टाब्दे इदं भाष्यं प्रथमतया प्रकाशितमासीत्। पश्यतु, ग्रन्थकारः कर्णाटकदेशस्य, ग्रन्थस्य प्रथमप्रकाशनं लाहोर्तः भवति। भारतस्य दक्षिणदिशात् तत्र कोणे किम् उत्तरे एव अस्य प्रकाशनं भवति। दक्षिणात् गत्वा उत्तरे प्रकाशनं भवति। अत्र तत्र यत् अवशिष्टम् अंशम् आसीत् विनष्टं जातमस्ति, अपरे अंशाः विनष्टाः सञ्जाताः सन्ति। पुनः तेन उक्तमस्ति
तत्र उद्गीतभाष्यस्य विपुला सामग्री उपयोगं कृत्वा सायणभाष्यस्य यदा प्रकाशनं कृतं वैदिकसंशोधनमण्डलेन यदा सायणभाष्यस्य परिनिष्ठितः पाठः प्रकाशितः तदानीमेव प्राप्तस्य उद्गीतभाष्यस्य उपयोगं कृत्वा एव ते प्रकाशितवन्तः। कतिपयाः भागाः त्रुटिताः, कतिपयाः भागाः मिश्रिताः इति अपि वक्तुं शक्नुमः इति। पुनः तदनन्तरं गच्छामः माधवभट्टः। माधवभट्टः वेङ्कटमाधवः प्रसिद्धः, माधवभट्टः तथैव न प्रसिद्धः अस्ति। वेङ्कटमाधव प्रसिद्धः, माधवभट्टः इति केवलं नामतः जानन्तु। चतुर्थः भाष्यकारः ऋग्वेदस्य माधवभट्टः। मया उक्तं त्रयः माधवाः सन्ति। एषः एकः माधवभट्टः ऋग्वेदस्य भाष्यकारः। माधवभट्टः ऋग्वेदस्य अपरः भाष्यकारः। ऋग्वेदस्य अपरः भाष्यकारः अपरः भाष्यकारः तत्र माधवत्रयम् इति एकः तु सायणमाधवः, सायणमाधवः यः माधवाचार्यः, एषः एकः माधवभट्टः। ऋग्वेदनस्य सम्बन्धिताः भट्टत्रयाः भट्टाः त्रयः भट्टाः सन्ति। तत्र एकः माधवभट्टः ऋग्वेदस्य प्राचीनः एकः भाष्यकारः, अपरः वर्तते वेङ्कटमाधवः, एषः अपि प्राचीनः भाष्यकारः। तदनन्तरं सायणमाधवः, तत्र माधवाचार्यः इति माधवाचार्यः अपि अत्र ऋग्वेदस्य भाष्ये सायणमाधव इति उभयोः तत्र योगदानं वर्तते इति वक्तुं शक्नुमः। तत्र माधवभट्टस्य विषये तत्र कतिपये विद्वांसः गवेषकाः तत्र किं मतपार्थक्यं कुर्वन्ति माधवानां विषये। यः वेङ्कटमाधवः सः माधवभट्टः, परन्तु तथैव न। माधवभट्टः आदौ एव भाष्यकारः, तदनन्तरम् एव वेङ्कटमाधवः भाष्यकारः इति। तत्र नामानुक्रमणि आख्यातानुक्रमणि इति ग्रन्थद्वयम् अनेन लिखितमस्ति। शब्दानाम् अर्थप्रकाशने एव अस्य महत् योगदानं वर्तते। माधवभट्टस्य भाष्ये माधवभट्ट अनुक्रमणि नाम किं छात्राः जानन्ति वा? माधवभट्टस्य भाष्ये अनुक्रमणि यथा तत्र नामानुक्रमणि आख्यातानुक्रमणि इति उपलभ्येते। अनुक्रमणि नाम को जानाति? उपलभ्येते। अनुक्रमणि वेदाङ्गसाहित्यात् अनन्तरम् एव अस्माकं ग्रन्थेषु वर्तते। वैदिकवाङ्मयस्य अन्तर्गतम् अनुक्रमणि साहित्यं। तर्हि अनुक्रमणि नाम किम्? अरे अनुक्रमणि माने जानिछ? अनुक्रमणि ग्रन्थ अछि आमर, जेमति आर्षानुक्रमणि, छन्दोनुक्रमणि, देवतानुक्रमणि, मन्त्रानुक्रमणि, सर्वानुक्रमणि, ए सब ग्रन्थ आमर वैदिक वाङ्मय रे वेदांग परे अछि। ए सब जिंस माने वेदांग साहित्य आमे पढ़िबा, वेदांग साहित्य परे पुणी वैदिक साहित्यर विस्तृति कौन? ताहले अनुक्रमणि साहित्य एवं कोश ग्रंथ माने होचंती वैदिक साहित्यर विस्तृति। तेबे अनुक्रमणि माने अनुक्रमणि कहिला माने अल्फाबेटिकल ऑर्डर रे लिखा हेथिबो। आउ नामानुक्रमणि ता माने ऋग्वेद रे जेते ना पढ़ाई छै, ना माने नाउन्स म कहिले सुबंत पद, तार अनुक्रमणि ए भाष्यकार तांग भाषा रे देइचंती। बहुत बड़ कथा, एते ना पढ़ाई छी। आ आख्यात अनुक्रमणि, आख्यात कहिले तुमे जो आख्यात शब्दर अर्थ म तुमको कहि छी, परक्रिया पूरा कल्प व्यवधारण कल्पना आख्यात रे जाउची। तेबे ऋग्वेद रे आख्यात मध्ये भरपूर हेगी रहिची, जथा पूर्व उर्वशे संवाद गुडा भी गोटे आख्यान। ता सहित तुमको मु अश्विनी सूक्त विषय थरे कहितली। 25 टा मंत्र अछि, 116 नंबर, तार नंबर होची 116। से 25 टा मंत्र अछि, 25 टा मंत्र रे पहिले 23 टा आख्यान भरपूर हेगी अछि। प्रति मंत्र रे गोटे आख्यान संयोजित हेछि। परवर्ती समय रे सेटा विस्तृति लाभ करिछि।
ତେଣୁ ଏଇ ଯୋଉ କଥା ଗୁଡାକ ଅଛି ପିଲେ, ତେଣୁ ଏଇ କଥା ମାନଙ୍କୁ ସେ ଆଲଫାବେଟିକାଲି ସବୁବେଳେ ବର୍ଣ୍ଣ ରାଶି କ୍ରମରେ ସଜେଇବାଟାକୁ ଅନୁକ୍ରମଣ ବୋଲି କୁହାଯାଏ। ଆମର ପିଲାମାନେ ଯେତେବେଳେ ଏମଫିଲ୍ କରୁଛନ୍ତି, ପିଏଚଡି କରୁଛନ୍ତି, ସେତେବେଳେ ତାଙ୍କ କାମ ଭିତରେ ସେମିତି ସେମାନେ ଶବ୍ଦାନୁକ୍ରମଣୀ ଦଉଛନ୍ତି, ଯଦି ସୂତ୍ର ବହୁତ ପ୍ରୟୋଗ ହେଇଛି ସୂତ୍ରାନୁକ୍ରମଣୀ ଦଉଛନ୍ତି ହେଲା, ଯଦି ତାଙ୍କର ମନ୍ତ୍ର ମନ୍ତ୍ର ସେମିତି ବହୁତ ୟୁଜ କରିଛନ୍ତି ମନ୍ତ୍ରାନୁକ୍ରମଣୀ ଦଉଛନ୍ତି। ହଁ, ତ ଏଇଭଳି ଭାବରେ ଅନୁକ୍ରମଣୀ ମାନେ ଆଲଫାବେଟିକାଲ ଅର୍ଡରରେ ଗୋଟେ ଜିନିଷକୁ ସଜେଇବା, ଯୋଉ ଶବ୍ଦରେ ତାକୁ କହିଲ ସେ ଶବ୍ଦରେ ତାକୁ ସଜେଇବା। ହଁ, ଅନୁକ୍ରମଣୀ ସାହିତ୍ୟ ବହୁତ ଅଛି ଆମର। ହଁ, ପୁରା ଋଗ୍ବେଦରେ କେତେ ଋଷି ତାର ଅନୁକ୍ରମଣୀ ଅଛି, କେତେ ଛନ୍ଦ ତାର ଅନୁକ୍ରମଣୀ ଅଛି ହେଲା, ତାପରେ ଦେବତା କେତେ ତାର ବି ଅନୁକ୍ରମଣୀ ଅଛି। ତେଣୁ ସେଗୁଡାକ ସବୁ ଆମର ଅକ୍ଜୁଲାରୀ ଟେକ୍ସଟ ବୋଲି କୁହାଯାଏ। ଅକ୍ଜୁଲାରୀ ମାନେ ପଛ ପରେ ଯୋଉଗୁଡାକ କଣ ଆନୁଷଙ୍ଗିକ, ଆନୁଷଙ୍ଗିକ ପଛରେ ଯୋଡା ହେଇଛି, ପରେ କୁହା ହେଇଛି, ତାକୁ କୁହାହେଇଛି। ତେବେ ଏଇଟା ଗୋଟେ ବୈଶିଷ୍ଟ୍ୟ ତାଙ୍କର। ସେ କହୁଛନ୍ତି ସମାନ କ୍ରିୟାର୍ଥବାଚୀ ପଦମାନ ଋଗ୍ବେଦରେ ସମାନ କ୍ରିୟା ଅର୍ଥବାଚୀ ପଦମାନଙ୍କୁ ମଧ୍ୟ ସେ ଏକାଠି କରିଛନ୍ତି। ଋଗ୍ବେଦସ୍ୟ ବହୁତ କାମ କରିଛନ୍ତି। ଋଗ୍ବେଦସ୍ୟ ସମାନ क्रियार्थानां संग्रहः तेन कृतः अस्ति। संग्रहः तेन कृतः अस्ति। तेन कृतः अस्ति। तार संग्रह करिसंति पिलामाने। स्वरानुक्रमणी, निर्वचनानुक्रमणी, हाँ क्या जैसे निर्वचनानुक्रमणी, अनिर्वचन शब्द मानकर जो निर्वचन अछि तार अनुक्रमणी देइछन्ति, पुनी छंदानुक्रमणी। हाँ, सबठु गुरुत्वपूर्ण होछि स्वरानुक्रमणी, जो स्वर प्रयोग हेछि ऋग्वेदरे तार मध्ये से अनुक्रमणी देइछन्ति बोली एठी कहा जाउछि। हाँ, निर्वचनानुक्रमणी अस्मिन् क्रमे तेन क्रमणी ए ग्रंथ उपलब्ध यदि होतो पढ़िबा कथा निश्चित भावरे। निर्वचनानुक्रमणी, तदनन्तरं छन्दोनुक्रमणी, तदनन्तरं छन्दोनुक्रमणी, ततः स्वरानुक्रमणी च। स्वरानुक्रमणी च प्रदत्ताः सन्ति। एसबु विषय से कहते से भी से निरुक्त एवं निघंटु एवं निरुक्तर साहाय्य नहीं प्रायतः साहाय्य ही ग्रंथर तांकर भाष्य को रचना करिसेंती। तांकर वैशिष्ट्य होछि जे से अनुक्रमणी कथा जोटा कि परवर्ती साहित्य रे आसीबा हमर वैदिक वाङ्मय अंतर्गत हबो, तार से प्रारंभ निज भाष्य रे करिसेंती। एठो एई भाष्य रे ही से कथा हेछि। तापरे सेठी कहउछंती जे याको अनुसरण करिवे परवर्ती समय रे सायण माधव आंकर भाष्य को अनुसरण करिसेंती। स्कंद स्वामी जो कथा कहिसेंती ताकू मध्य ई अनुसरण करिसेंती। स्कंद स्वामिनः प्रभावः, जेहेतु से स्कंद स्वामी निघंटु निरुक्त को अनुसरण करथिले भाष्य रचना बेले, जेहेतु ये भी निरुक्त निघंटु निरुक्त को अनुसरण करछन्ति, तेणु स्कंद स्वामींकर प्रभाव आंकर भाष्य रे रहिछि बोली आमे कहिबा। स्कंद स्वामिनः भाष्यम, स्कंद स्वामिनः भाष्यस्य प्रभावः भाष्यस्य नहले निर्वचनानुक्रमणी कहिबे केनते, निरुक्त को मुख्य आधार करिक यदि भाष्य रचना बेले से धरिथिबे तेबे से ए सब निर्वचन अनुक्रमणी ए सब कथा से कहि पारुचंती। भाष्यस्य प्रभावः स्कंद स्वामिनः भाष्यस्य प्रभावः अस्य भाष्य उपरि दृश्यते। अस्य भाष्यस्य उपरि दृश्यते। अस्तु। हाँ, अस्य भाष्यस्य उपरि दृश्यते। हाँ, तो अस्य समयस्य विषये मतपार्थक्यं दृश्यते। केपि गवेषकाः वदन्ति स्कन्दस्वामिनः प्रागपि अयम् अयं किं तत्र माधवभट्टः आसीत् भाष्यकाररूपेण।
सायणाचार्यस्य समयः 14 शतकः, वेङ्कटमाधवस्य समयः दशमशतकः, स्कन्दस्वामिनः समयः सप्तमशतकः। एषः तत्पूर्ववर्ती इति अथवा स्कन्दस्वामिनः परवर्ती इति अस्मिन् विषये मतपार्थक्यं वर्तते। अयं स्कन्दस्वामिनः स्वामिनः କାରଣ କାରଣ କଣ କହିଲ, ସେମାନେ ନିଘଣ୍ଟୁ ଏବଂ ନିରୁକ୍ତକୁ ଅନୁସରଣ ଦୁଇ ଜଣ ଯାକ କରିଛନ୍ତି, ତେଣୁ କିଏ କାହାକୁ ଅନୁସରଣ କରିଛି ସେ ବିଷୟରେ ସନ୍ଦେହ ଅଛି। ଅୟಂ ସ୍କନ୍ଦ ସ୍ୱାମିନः ପରବର୍ତ୍ତୀ ପୂର୍ବବର୍ତ୍ତୀ ବା परवर्ती पूर्ववर्ती वा पूर्ववर्ती वा इति विषये मतपार्थक्यं दृश्यते। मतपार्थक्यं दृश्यते बुझिला, मतभेद देखिବାକୁ मिले। एठी मने रख, गोटे जगार एकाठी लिखि रख ताकू। स्कंद स्वामिनः समयः सप्तम शतकः, स्वामिनः समयः सप्तम शतकः, वेङ्कटमाधवस्य पढ़िबा आमे एबे। वेङ्कटमाधवस्य समयः वेङ्कटमाधवस्य समयः दशमशतकः, तथा सायणाचार्यस्य समयः सायणाचार्यस्य समयः चतुर्दशशतकः, सरि चतुर्दशशतकः इति। वेङ्कटमाधवः, तदनन्तरं वेङ्कटमाधवः एषः एकः प्राचीनभाष्यकारः। यदा भवद्भिः तत्र ऋग्वेदवैदिकप्रकरणम् इति ग्रन्थः पठितः अस्ति, तत्र वेङ्कटमाधवस्य मतानि अपि तत्र लिखितानि सन्ति अधः। प्रति मन्त्रम् अधः वेङ्कटमाधवः सम्पूर्णस्य ऋग्वेदस्य उपरि अस्य भाष्यम् अवाप्यते। अस्य सम्पूर्णं भाष्यम् अवाप्यते। सम्पूर्णस्य ऋग्वेदस्य उपरि अस्य भाष्यं प्राप्यते। अस्य समयनिर्धारणविषये एषः अस्य मातृगोत्रः, तस्य पिता पितामहादीनां विषये अपि अस्य पितामहस्य नाम माधवः, पिता वेङ्कटाचार्यः, मातामहः भवगोलः, मातुः नाम सुन्दरी। अस्य पितामहस्य नाम माधवः, पितुः नाम वेङ्कटाचार्यः, मातामहस्य नाम मातामह शब्द कौन अर्थ? अरे मातामह शब्द कौन अर्थ? मातामह अज्जा, भवगोलः तथा मातुः नाम सुन्दरी च। तथा लगिला और च कहवानी, सुन्दरी च, सुन्दरी इति। अस्तु, मातृगोत्रः वशिष्ठः, पितृगोत्रः कौशिकः। मातृगोत्रः वशिष्ठः कस्य मण्डलस्य ऋषिः?
शोभनं स्वगोत्रं स्वगोत्रं कौशिकः कौशिकः नाम विश्वामित्रः कौशिकः इति अस्यापि अनुजः आसीत् तस्य अनुजस्य नाम सङ्कर्षणः अस्य अनुजस्य नाम अनुजस्य शब्दस्य कः अर्थः अनुज इति शब्दस्य कः अर्थः सानो भाई सङ्कर्षणः पुत्रद्वयस्य नाम गोविन्दः वेङ्कटः परिवारे वेङ्कटनामः अतीव प्रसिद्धः वेङ्कटः तथा गोविन्दः इति द्वयस्य नाम इति तस्य समय निर्धारणाय तत्र बहुविधानि साधनानि तत्र स्वीकृतानि सन्ति सायणेन स्वस्य ऋग्वेदस्य दशममण्डलस्य एकस्य श्लोकस्य भाष्ये माधवभट्टस्य सम्मत्या यत् उल्लिखितमस्ति तदेव वेङ्कटमाधव इति न तु माधवभट्टः ततः निश्चयेन एषः वेङ्कटमाधवः सायणाचार्यात् पूर्ववर्ती इति वक्तुं शक्यते निघण्टुभाष्ये देवराजजज्वा इति निघण्टोः भाष्यकारः देवराजजज्वा तस्सोऽपि स्वस्य भाष्ये उपद्घाते वेङ्कटाचार्यतनयः माधवः इति वेङ्कटाचार्यः इति पितुः नाम वेङ्कटाचार्यतनयः माधवः इति उल्लिखितवान् अस्ति अनेन ज्ञायते यत् तत्र देवराजजज्वानः पूर्ववर्ती अयं वेङ्कटमाधवः पुनः कोशकारेण केशवदासस्वामिना अपि स्वस्य कोशग्रन्थे नानार्थार्णव अर्णव नाम समुद्र नानार्थनवसङ्क्षेप इति ग्रन्थे अस्य माधवाचार्य सुरी इति नाम्ना उल्लिखितवान् अस्ति अनेन ज्ञायते यत् एषः सायणात् अपि प्राग्वर्ती पूर्ववर्ती पुनः तत्र देवराजजज्वानः अपि पूर्ववर्ती तथा कोशकारस्य केशवस्वामिनः अपि पूर्ववर्ती इति वयं वक्तुं शक्नुमः अस्य समयः तत्र किं तत्र 12शतकस्य अन्तिमभागः इति वक्तुं शक्नुमः त्रयोदशशतकात् प्राक् तत्र निश्चयेन 14शतकात् निश्चयेन प्राग्वर्ती अयं भाष्यकारः इति वक्तुं शक्नुमः इति मतत्रयं लिखतु छात्राः मतत्रयं भवतां पुस्तके अपि लिखितं स्यात् सायणाचार्येण एकस्य मन्त्रस्य दशममण्डलस्य 1083 इति मन्त्रस्य व्याख्यायाम् उल्लिखितमस्ति यत् वेङ्कटमाधवस्य भाष्ये तत् उपलभ्यते इति तत्र अनेन अयं वेङ्कटमाधवः सूचितः भवति पुनः द्वितीयमत देवराजजज्वानः निघण्टुभाष्ये अपि तत्र वाक्यं लिखितमस्ति श्रीवेङ्कटाचार्यतनयस्य माधवस्य इति यत् लिखितमस्ति अयं वेङ्कटमाधवः तृतीयतः नानार्थार्णवसङ्क्षेप इति कोशग्रन्थस्य प्रारम्भे श्रीकेशवस्वामिना अपि अस्य नाम स्वीकृतमस्ति अतः अयमेव अस्य समयः त्रयोदशख्रीष्टाब्दात् प्रागेव स्यात् ख्रीष्टाब्दात् प्रागेव स्यात् अस्तु अस्य भाष्यम् अत्यन्तं संक्षिप्तभाष्यमिति वक्तुं शक्नुमः अस्य समयः कतिपयानां विदुषां मतेन अस्य समयः 1050 ରୁ 1150 ଭିତରେ ବୋଲି କେହି କେହି କହୁଛନ୍ତି ଖ୍ରୀଷ୍ଟାବ୍ଦ ମଧ୍ୟ ଇତି
इष्टाब्द मध्ये इति। इति। अस्य भाष्यं वेङ्कटमाधवस्य भाष्यं सङ्क्षेपभाष्यं माधवस्य भाष्यं संक्षिप्तं भवति। भाष्यं संक्षिप्तं भवति। संक्षिप्तं भवति। वर्जयन् शब्दविस्तारं शब्दैः कतिपयैः इति वाक्यात् एव एतत् ज्ञातुं शक्यते। तेनैव लिखितमस्ति। शब्दविस्तारं व्यतिरिच्य कतिपयैः शब्दैः एव मया भाष्यं क्रियते इति तेन स्वयमेव लिखितमस्ति। अनेन ज्ञायते यत् अस्य भाष्यस्य वैशिष्ट्यम् इति एकं भाष्यस्य वैशिष्ट्यं भाष्यस्य वैशिष्ट्यमिति करोतु। भाष्यस्य वैशिष्ट्यमिति लिखतु। ए वाक्यटा अच्छी तुम बहिरे वर्जयन शब्द विस्तारम पिलामाने वर्जयन शब्द विस्तारम शब्दैः कतिपयैः इति। ठीक अस्तु तर्हि तत् लिखतु। शब्दैः कतिपयैः इति उल्लेखात् इन्वर्टेड् रखिब ताकु इति उल्लेखात् तस्य भाष्यं संक्षिप्तम् इति वक्तुं शक्यते। तस्य भाष्यं संक्षिप्तम् इति वक्तुं शक्यते। अस्तु। तत्र पुनः व्याकरणस्य निरुक्तव्याकरणयोः सहायेन अस्य भाष्यं कृतं। निरुक्तव्याकरणयोः सहायेन तेन भाष्यं कृतमस्ति। संहितायास्तु तृतीयांशं विजानन्ति अधुनातनः। तस्य मतेन अधुना ये विद्वांसः वर्तन्ते ते संहितायाः तृतीयांशं केवलं जानन्ति। ତିନି ଭାଗରୁ ଭାଗ୍ୟ ଜାଣିଛନ୍ତି ବିଦ୍ୱାନ ମାନେ ଏ କଥା ସେ କହୁଛନ୍ତି। ତ ଏଇଭଳିଆ ସେ କହୁଛନ୍ତି। निरुक्त व्याकरणयोः आसीत् जेसां परिश्रमः को माने से माने जो माने एक तृतीयांश ग्रंथ शास्त्र संहिता भाग को मंत्र भाग को जानिचंती ना जो मानकर ज्ञान निरुक्त एवं व्याकरण रे प्रचुर मात्रा रे अछि। बहुत परिश्रम जो माने निरुक्त एवं व्याकरण रे करचंती। अथ जे ब्राह्मणार्थानां विवेक्तारः कृतश्रमः एवं ब्राह्मण रे जो माने अर्थ करबा को परिश्रम करूचंती शब्द रीतिं विजानन्ति ते सर्वं कथयन्ति अपि। आ ब्राह्मण ग्रंथ रे मध्ये जो मानकर प्रवेश अछि से माने भी संहिता भाग को जानिचंती। ता माने संहिता जानिबा को हेले ब्राह्मण व्याकरण निरुक्त ए तीनटा जाक को विशेष भाव रे जानिबा दरकार बोली ए श्लोक तांकर सूची दोछि। सेतिकी कथा लेखिकी तांका विषय रे हम सारिबा। संहिता साहित्ये ज्ञानार्जनार्थं निरुक्त व्याकरण ब्राह्मणग्रन्थेषु श्रमः आवश्यकः। एको परिश्रम करके जे पढ़िथिबो सी संगीता को ठीक रे बुझिबो ए कथा एठी से सूचना दउछंती हैला। तापरे धनुष्क जज्वा आनंद तीर्थ ए सब अछि। तो आमे एमाने एते गुरुत्वपूर्ण नुहंती। धनुष्क जज्वा केवल नाम मात्रेण एव धनुष्क जज्वा इति जानातु।
धनुष्कजज्वा इति ऋग्वेदस्य भाष्यकारः अस्ति। धनुष्कजज्वा वेदत्रयस्य अयं भाष्यकारः इति तत्र एकस्मिन् सुदर्शनमीमांसा इति ग्रन्थे अवाप्यते। वेदत्रयस्य अयं भाष्यकारः इति इति सुदर्शनमीमांसा इति ग्रन्थे अवाप्यते, उल्लिखितमस्ति। सुदर्शनमीमांसा इति ग्रन्थे उल्लेखः प्राप्यते। त्रिवेदी भाष्यकारः इति अस्य अपरं नाम। त्रिवेदी भाष्यकारः तीन वेदरे जहार ज्ञान अच्छे से त्रिवेदी ये टाइटल सब सहित होइछन। चतुर्वेदी चारि वेदरे जहार ज्ञान अच्छे ए प्रकार हेइछि प्रकृत रे। त्रिवेदी भाष्यकारः त्रयीनिष्ठबुद्धः। त्रिवेदी भाष्यकारः त्रयीनिष्ठबुद्धः इति अस्य अपरं नामद्वयम्। तांकर समय 1600 विक्रम संवत 1600 विक्रम संवत आ ए भितर पार्थक्य अछि। हमर ख्रीष्टाब्द जहा हबो विक्रम संवत से हबनी। विक्रम संवत 16 अस्य समयः इति मन्यते। अस्य समयः इति मन्यते। हैला एतिकी बोली ए विषय तांका विषय जानिलो। आ विशेष किछि नहीं कहिबार। आनंद तीर्थः अपि एकः ऋग्वेद भाष्यकारः। आनंद तीर्थः एते न प्रसिद्धः तथापि केवलं सूचनार्थं मया उच्यते। अस्य अपरं नाम मध्वः। अस्य अपरं नाम मध्वः। एषः द्वैतवादी माध्वाचार्य संप्रदाय नहीं पिले माने जानिଛ माधव संप्रदाय वैष्णव संप्रदाय गोटे। एषः माध्वाचार्य इति वैष्णव संप्रदायस्य इति द्वैत एषः माध्वाचार्यस्य द्वैत संप्रदायस्य इति उच्यते। माध्वाचार्यस्य द्वैत संप्रदायस्य इति उच्यते। एवं रूपेण तत्र गीतायां यत् भगवतः स्वरूपम् उच्यते तेन गीतायाः सहायेन एव भाष्यस्य वेदभाष्यं कृतवान् अस्ति। एतत् सर्वं तेन आदिभौतिकम् आदिदैविकम् आध्यात्मिकम् इति त्रिविधाः अर्थाः अस्य भाष्ये वाप्यते। भौतिकः आधिदैविकः देवता को अधिकार करी जोटा, आध्यात्मिक आत्मा को अधिकार करी जोटा, आध्यात्मिक इति त्रिविधः अर्थः तेन संकेतितमस्ति। संकेतितः अस्ति। तेन संकेतितः अस्ति। अस्य भाष्यस्य उपरि टीका नरसिंहेन लिखितमस्ति। अस्य भाष्यस्य उपरि टीका
अस्य भाष्यस्य उपरि टीका नरसिंहेन लिखितमस्ति। एषः अपरः वैदिकविद्वान् नरसिंहेन लिखिता अस्ति। यस्याः नाम टीका स्त्रीलिङ्गवाची, तदर्थं यस्याः नाम भावरत्नकाशिका। भावरत्न काशिका इति। भावरत्नकाशिका इति। अयमेव तत्र तीर्थ आत्मानन्दः इति अपरः अपि भाष्यकारः वर्तते। आत्मानन्दः ऋग्वेदस्य आत्मानन्दः अपरः ऋग्वेदभाष्यकारः अश्ववाम्यसूक्तस्य उपरि अनेन ऋग्वेदस्य अश्ववाम्यसूक्तस्य उपरि विस्तृतं भाष्यं लिखितमस्ति। ऋग्वेदस्य अश्ववामीयसूक्तस्य उपरि विस्तृतं भाष्यं लिखितमस्ति। विस्तृतं भाष्यं लिखितमस्ति। अश्ववाम्यसूक्तं भवति प्रथममण्डलस्य अष्टचत्वारिंशत् एकशत। अश्ववाम्यसूक्तर नंबर मन रख पिले 148 एटा होछि अश्ववाम्यसूक्त ऋग्वेदर। एथिरे बहुत मंत्र अछि। तो अश्ववाम्यसूक्तर मंत्र से लिखिछंती बोली एथिरे कुहा गला पूरा संपूर्ण ऋग्वेदर यद्यपि करि नाहंती तथापि बहुत जन ग्रंथकर्ता ना यथा विज्ञानेश्वर स्मृतिचंद्रिकार रचयिता देवण भट्ट ये सब एमानकर ना से नहीं जेबे कि विज्ञानेश्वर समय होची 1070 रु 1100 एवं तत्र सेपटे देवण भट्टंकर समय होची त्रयोदश शताब्दी। तेणु एमानकर समय जेहेतु से नहीं तेणु आंकर समय निश्चित भाव में चतुर्दश शतक कारण त्रयोदश शतक पर्यंत लोकंकर ना से नहीं आंकर समय आत्मानंदस्य समय चतुर्दश शतक इति वक्तुं शक्यते। गोटे धाड़ी लेखिकी लेखिब तो मिताक्षरायाः मिताक्षर गोटे टीका मिताक्षरायाः कर्ता कर्तुः मिताक्षरा विज्ञानेश्वरस्य तांकर समय को ब्रैकेट रे लिखि दियो 1070 रु तांकर समय हो 1100 एति कम समय जमा मिताक्षर लेखिबार समय हुए तो सेटा हे थाए तो इति तथा स्मृति चंद्रिकायाः रचयितुः देवणभट्टस्य समयः त्रयोदश शतकम् एवं त्रयोदश शतकं नामग्रहण कारणात् अयं चतुर्दश शतकीयः इति वक्तुं शक्यते। चतुर्दश शतकीयः इति वक्तुं शक्यते। अस्तु इदानीं तत्र विष्णुधर्मोत्तरपुराणे अधियज्ञ विषयं
स्कन्धाविभाष्य स्कन्दादिभाष्यं निरुक्तम् अधिदैव विषयं तद इदन्नु भाष्यम् अध्यात्मविषयमिति न च भिन्नविषयाणां विरोधः अस्य भाष्यस्य मूलं विष्णुधर्मोत्तरम् अस्य भाष्यस्य मूलं विष्णुधर्मोत्तर इति पुराणविशेषः वर्तते इति वक्तुं शक्नुमः अस्य भाष्यस्य मूलम् आधारः वा विष्णुधर्मोत्तरपुराणम् विष्णु धर्म देखुच सब शास्त्र सहित सब शास्त्र केमती जोड़ा है विष्णु धर्मोत्तर पुराण पुराण जोड़ा है आसांगे गोटे भाष्य जी पुराण को अनुसरण करके भाष्य कर तब पुराण विषय में सम्यक ज्ञान टिके ज्ञान तो रहा दरकार नचेत बुझा केमती हाँ तेणु सब पाठ सब सहित संयोजित जोड़ी माने तुम्हें जदि सामान्य ज्ञान सब विषय न रख गोटे कौन भी निर्दिष्ट विषय पूर्ण ज्ञान आमको हवा को बहुत कष्ट हम विष्णु धर्मोत्तर पुराणम विष्णु धर्मोत्तर पुराणम तापरे सायणाचार्य विषय मो पर क्लास रे कहबी कारण बहुत कथा तांका विषय रे टिके दिया है मो किंतु बहुत जिनस तांका विषय रे हम जानिया दरकार एवं इंपोर्टेंट मोस्ट इंपोर्टेंट सायणाचार्य तम पे आ भीतर इंपोर्टेंट हेले किए प्रथम स्कंद स्वामी निश्चित इंपोर्टेंट लेखिकी रख ताको मार्क करके रख स्कंद स्वामी इंपोर्टेंट स्कंद स्वामी का परे उद्गीत इंपोर्टेंट उद्गीत परे तुमर वेंकट माधव इंपोर्टेंट हाँ वेंकट माधव इंपोर्टेंट वेंकट माधव पर सायणाचार्य इंपोर्टेंट सायणाचार्य नेक्स्ट पर क्लास रे परवर्ती समय रे पढ़िबा सोमवार दिन तुमरा नै एक्स्ट्रा क्लास नै जेबी हेले सरीबो